येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः पुनश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शब्दानुशासनम् अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पदः। विहान अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। पूर्वापराधरोत्तरम् पूर्वापराधरोत्तरम् एकदेशिनैकाधिकरणे अर्धन्नपुंसकम् द्वितीय तृतीय चतुर्थ तुरीयाण्यन्यतरस्याम् क्षम्यतां तुर्याण्यन्यतरस्यामेव द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् आप्तापन्ने च द्वितीयया प्राप्तापन्ने च द्वितीयया कालाः परिमाणिना नै ईषदकृता षष्ठी याजकादिभिश्च न निर्धारणे पूरणगुणसुहितार्थ तदव्ययतव्यसमानाधिकरणेन तेन च पूजायाम् अधिकरणवाचिना च कर्मणि च त्रिजकाभ्याङ्कर्तरि कर्तरि च नित्यं क्रीडाजीविकयोः कुगतिप्रादयः उपपदमतिं अमैवाव्ययेन तृतीया प्रभृतीन्यन्यतरस्याम् शेषो बहुव्रीहिः अनेकमन्यपदार्थे
अनेकमन्यपदार्थे अनेकमन्यपदार्थे संख्यया व्यया सन्नदूराधिक संख्याः संख्या संख्या संख्यया व्यया सन्ना दूराधिकसंख्याः संख्यया व्यया सन्ना दूराधिकसंख्याः एकं कार्यं कुर्मः संख्यया व्यया सन्नादूराधिक संख्यया व्यया सन्ना दूराधिक संख्यया व्यया सन्ना दूराधिक संख्या संख्येये संख्या संख्येये संख्या संख्येये दिङ्नामान्यन्तराले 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 तत्र तेनेदमिति स्वरूपे तत्र तेनेदमिति स्वरूपे तत्र तेनेदमिति स्वरूपे तेन सहेति तुल्ययोगे तेन सहेति तुल्ययोगे तेन सहेति तुल्ययोगे चार्थे द्वन्द्वः चार्थे द्वन्द्वः उपसर्जनं पूर्वम् उपसर्जनं पूर्वम् राजदन्तादिषु राजदन्ताधिषु परम् द्वन्द्वेघि द्वन्द्वेघि अजाद्यदन्तम् अजाद्यदन्तम् अल्पाच्तरम् अल्पाच्तरम् सप्तमी विशेषेण सप्तमी विशेषणे बहुव्रीहौ सप्तमी विशेषणे बहुव्रीहौ निष्ठा निष्ठा वाहिताग्न्यादिषु वाहिताग्न्यादिषु कडाराः कर्मधारये कडाराः कर्मधारये पूर्वापराधरोत्तरं तृतीया प्रभृतीन्यष्टादश पूर्वापराधरोत्तरं तृतीया प्रभृतीन्यष्टादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः अहं तत्र द्वितीयपादमपि आरम्भं करिष्यामि द्वितीयपादस्य द्विवारं पाठः अभवत् इदानीं द्विवारम् अभवत् द्विवारम् अभवत् वा आं सर् अस्तु एकं कार्यं कुर्मः पुनरावर्तनं कुर्मः अनन्तरं समयमस्ति चेत् कुर्मः ये केऽपि वक्तुकामाः कृपया हस्तं प्रसारयन्तु those who wish to tell. First thing is, so first I would like to call upon those who have memorized. Let me lower all the attendees' hands. First, those who have memorized, kindly lift your hands and tell only those padas which you have not told. Okay. So first memorizers, we will go for memorizers first. So Raghavendra Rao, which pada you are going to tell? द्वितीय पाद द्वितीयाध्याय. Dvitiya pada you are going to tell. Memorized. Yeah. Already you have memorized. Yeah. Okay. Uttam. पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे अर्धं नपुंसकं द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्यां प्राप्तापन्ने च द्वितीयया कालाः परिमाणिना नञ्
ईषदकृता षष्ठी याजकादिभिश्च न निर्धारणे पूरणगुणसुहितार्थसदव्ययतव्यः समानाधिकरणेन तेन च पूजायाम् अधिकरणवाचिना च कर्मणि च त्रिजकाभ्यां कर्तरि च नित्यं क्रीडाजीविकयोः कुगतिप्रादयः उपपदमतिम् अमैवाव्ययेन तृतीयप्रभृतीन्यन्यतरस्यां त्वा च शेषो बहुव्रीहिः अनेकमन्यपदार्थे सङ्ख्ययाव्ययासन्नादूराधिकसङ्ख्याः सङ्ख्येये दिङ्नामान्यन्तराले तत्र तेनेदमिति स्वरूपे तेन सहेति तुल्ययोगे चार्थे द्वन्द्वः उपसर्जनं पूर्वं राजदन्तादिषु परं द्वन्द्वे घी अजाद्यदन्तम् अल्पाच्तरं विशेष सप्तमी विशेषणे बहुव्रीहौ निष्ठा वाहिताग्न्यादिषु कडाराः कर्मधारये पूर्वापराधरोत्तरतृतीयप्रभृतीन्यष्टादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। राघवेन्द्रराव महोदय तत्र संख्याव्ययासन्नादूरादि पुनः वदतु। संख्ययाव्ययासन्नाधूरादिख संख्याः सङ्ख्येये तत्र संख्यासङ्ख्येये एवं संख्ययाव्ययासन्नादूराधिकसङ्ख्यायाः सङ्ख्येये संख्यासङ्ख्येये एवं वक्तव्यं तावदेव। अनन्तरं अर्धं नपुंसकम् एकवारम् अर्धन्नपुंसकम् अर्धम् अपि एकं भवति अर्धं नपुंसकम् इति उच्यते। वेरि गुड्, धन्यवादः। धन्यवादः महोदय। Okay. Anybody who has by heart who can tell any pada, you can tell any pada without seeing. Please raise your hands. Sai Smriti, किमपि कृतवती वा साई स्मृति? अहं प्रथमाध्याये प्रथमः पादः एव कृतम्। प्रथमपादम् उक्तवती खलु पूर्वम्? आम् उक्तवती। अहं द्वितीयपादं कण्ठस्थीकरोमि। न कृतवती वा? अस्तु, द्वितीयपादं वदति वा इदानीम्? अहं थर्स्डे क्लास् मध्ये वक्तुम् इच्छामि। न श्रुतवान् अहम्। थर्स्डे क्लास् मध्ये वदामि। अस्तु, स्वीकृति। महोदय, अहं द्वितीयाध्याये द्वितीयः पादः वदामि। भगिनी प्रथमाध्याये द्वितीयः पादः वदति। प्रथममहं प्रश्नान् पृच्छामि। भवान् प्रथमाध्याये सर्वम् उक्तवान् वा? उक्तवान्। अहमपि उक्तवती महोदय। द्वितीयाध्याये प्रथमपादम् अहं न श्रुतवान्। नारायण उक्तवान् वा प्रथमपादम्? द्वितीयाध्याये प्रथमपादं न उक्तवान्। तद्वदति वा? अस्तु महोदय। एकं द्वितीयाध्याय अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः। भवान् स्क्रीन् मा पश्यतु, स्वयं वदतु। अस्तु। समर्थः पदविधिः सुबामन्त्रिते पराङ्गवत्सरे प्राक्कडारात् समासः पराङ्गवत्सरे प्राक्कडारात् समासः सह सुपा
अव्ययं अव्ययीभावः अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावाद्ययान् ववसर्गशब्द अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया सम्प्रति शब्दप्रादुर्भावपश्चाद्यथापूर्व्ययोगपद्यसादृश्यसम्पत्तिसाकल्यान्तवचनेषु यथा सादृश्ये यावदवधारणे सुप्रतिनामात्रार्थे लक्षशलाका संख्या अक्षशलाका अक्षशलाका संख्याः परिणा विभाषा अपपरिबहिरञ्चवः पञ्चम्या वाङ्मर्यादाभिविध्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य चायामः तिष्ठद्गुप्रभृतीनि च पारे मध्ये षष्ठ्या वा संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायां तत्पुरुषः अन्यपदार्थे संज्ञायां तत्पुरुषः द्विगुश्च द्वितीयाश्रितातीतपतितगतात्यर्थप्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे सामि कालाः अत्यन्तसंयोगे च तृतीयेन गुणवचनेन सदृशसमोनार्थकलह निपुणमिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पञ्चमी भयेन अपेतापोढमुक्तपतितापत्रस्तैरल्पशः स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः अस्तु धन्यवादाः श्रीकृति भवती वदतु आम् अस्तु महोदय सिद्धशुष्कपक्वबन्धैश्च ध्वाङ्क्षेण क्षेपे कृत्यैरणे संज्ञायां तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन दिक्सङ्ख्ये संज्ञायां तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वो द्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः महोदय उपमानानि सामान्यवचनैः
उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्याप्रयोगे विशेषणं विशिष्येण बहुलं पूर्वापरप्रथमचरमध्यमध्यमवीराश्च श्रेण्यादयः कृतादिभिः तेन नञ् विशिष्टेनानञ् सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौ जातिपदिप्रश्ने किं क्षेपे अपोटायुवतिस्तोककतिपयगृष्टिधेनुवशावेहद्वष्कयनी प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः पुनर्वदामि वा महोदय? पुनः वदतु। पोटायुवतिस्तोककतिपयगृष्टिधेनुवशावेहद्वष्कयनी प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः प्रशंसावचनैश्च युवाखलति पलितवलिनजरतीभिः कृत्यतुल्यासङ्ख्याः अजान्या कृत्यतुल्याख्या अजात्या वर्णावर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च समर्थोऽन्यपदार्थे च सिद्धशुष्कसन्महद्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः। धन्यवादः। अदृष्ट्वा एव उक्तवती वा दृष्ट्वा उक्तवती वा? दृष्ट्वा उक्तवती महोदय। अदृष्ट्वा वक्तव्यम्। आं महोदय। अदृष्ट्वा अग्रिमपर्याये अदृष्ट्वा वक्तव्यम्। अस्तु महोदय। धन्यवादाः। अरुण कुमार तुंगवेल। राम महोदय। अहं द्वितीयाध्याये प्रथमः पादः वदामि महोदय। अदृष्ट्वा? आं महोदय, दृष्ट्वा। दृष्ट्वा वा अदृष्ट्वा वा? अदृष्ट्वा महोदय, कण्ठस्थीकृतम्। अस्तु अस्तु, धन्यवादः। आं महोदय। वदतु महोदय। आं महोदय। अथ I will be following the screen for the others to follow and also by heart. So अदृष्ट्वा एव वदामि महोदय। you close your eyes and start telling. आं महोदय। आम्। अथ पाणिनीयसूत्रपाठे द्वितीयाध्यायस्य प्रथमः पादः समर्थः पदविधिः सुबामन्त्रिते पराङ्गवत्स्वरे प्राकरारात् समासः सह सुपा अव्ययी भावः अव्ययं विभक्तिः समीप समृद्धि वृद्ध्यर्थाभावत्यया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व्य यौगपत्य सादृश्य संपत्ति शाकल्यांत वचनेषु। Excellent. महोदय। यथा सादृश्ये यावदवधारणे सुप्रतीना मात्रार्थे अक्षशलाका संख्या प्रतिना विभाषा सुप्रतिना, तत्र प्रतीना दीर्घः नास्ति। सुप्रतिना मात्रार्थे सुप्रतिना मात्रार्थे एकनिमिषं, सुप्रतिना नास्ति, यतोहि तत्र विसर्गोऽपि नास्ति। सुप्रतिना मात्रार्थे अक्षशलाका संख्या परिना
विभाषा अपपरि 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 बहिरंचवः पंचम्या अपपरि अंचवः पंचम्या आंग मर्यादाभि आंग मर्यादाभि आंग मर्यादा आंग मर्यादाभिविद्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य च यामः तिष्ठद्गो प्रभृतीनि च पारे मध्ये षष्ठ्या वा संख्यावंस्येन नदीभिश्च अन्यपदार्थे च संज्ञायां तत्पुरुषः विघुश्च द्वितीया श्रुतातीतपतितगतात्यस्तप्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे सामी कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन बहुवचने गुणवचनेन तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमोनार्थ कलह निपुणमिष्टश्लक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकार्थवचने अन्येन व्यञ्जनं भक्ष्येन मिश्रीकरणं चतुर्थी तदर्थार्थ बलिहितसुखरक्षितैः पंचमी भयेन अपेतापोढ मुक्तपतितापत्रस्तैरल्पशः स्तोकान्तिकदूरार्थकृच्छ्रानिक्तेन सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च ध्वांशेन क्षेपे कृत्यैर्ऋणे संज्ञायां तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैकसद्वजरत्पुराणनव केवला समानाधिकरणेन दिक्संख्ये संज्ञायां तद्दितार्थोत्तरपदसमाहारे च संख्या पूर्वोद्विगुः कुत्सितानि कुत्सनैः पापानके कुत्सितैः उपमानानि सामान्यवचनैः उपमिदं व्याघ्रादिभिः सामान्याप्रयोगे विशेषणं विशेषेण बहुलं पूर्वापर प्रथम चरम जघन्य समान मध्य मध्यम वीराश्च श्रेण्यादयः कृतादिभिः तेन नञ् विशिष्टेनानञ् सन्महत्परमोत्तमोत्कृष्ट पूज्यमानैः वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौ जाति परिप्रश्ने किं क्षेपे पोटा युवतिस्तोक कतिपय घृष्टिदेन वशावेहद्बष्कयनि प्रवक्तृश्रोत्र्याध्यापका धूर्तैर्जातिः प्रशंसावचनैश्च युवा खलति पलितवलिन जरतीभिः वर्णो वर्णेन कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्यां मयूरविंशकादयश्च समर्थोऽन्यपदार्थसिद्धशुष्क सन्महत् द्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्यायस्य प्रथमः पादः। विहान आन्सर् स्वल्प भवान् किञ्चित् निर्वहणं करोतु के वदन्ति इति अहं पञ्चनिमेषे आगच्छामि। अस्तु सर। ये कण्ठस्थीकृतवन्तः सन्ति हस्तम् उन्नयन्तु इति प्रार्थना। अहं भवन्तं होस्ट् करोमि वा? अस्तु सर। अनन्तरं भवान् मह्यं पुनः होस्ट् करोतु। अस्तु सर। महोदय अहं कथम् उक्तवान्? सम्यक् उक्तवान्, किञ्चित् there is some sharpening in the pronunciation required. Okay, but which almost it is there. Kinchit your memory is good. I think sharpening, little bit of sharpening is required. Okay. ये कण्ठस्थीकृतवन्तः सन्ति हस्तम् उन्नयन्तु इति प्रार्थये।
Those who want to, those who have memorized the second adhyaya or first adhyaya can raise their hands. What we will do, Vihan, today we will practice only Dvitiyadhyaya Prathama Pada. So Astu, even if people have not memorized, if they can see and tell, let them also tell. Okay. Okay, sir. So those who want to see and tell also can tell. I have made you the host so that you can share the screen. Ramakrishna Shastri Mahodaya. नमस्कारः सर्वेभ्यः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः। समर्थः पदविधिः सुबामन्त्रिते पराङ्गवत् स्वरे प्राक्कडारात् समासः सह सुपा अव्ययी भावः अव्ययं विभक्ति समीप समृद्धि विरुद्धि वृद्ध्यर्थाभावात्यया संप्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्तवचनेषु यथा सादृश्ये यावदवधारणे सुप्रतिना मात्रार्थे अक्षशलाका संख्याः परिणा विभाषा अपपरिबहिरञ्चवः पंचम्या आङ्मर्यादाभिविध्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य चायामः तिष्ठद्गु प्रभृतीनि च पारे मध्ये षष्ठ्या संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायां तत्पुरुषः द्विगुश्च द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे सामि कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृश समोनार्थकलह निपुण मिश्रलक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः पंचमी भयेन अपेतापोढमुक्तपतितापत्रस्तैरल्पशः तोकान्तिकदूरार्थ कृच्छ्राणि तेन सप्तमी शौण्डैः शुद्ध धन्यवादः। धन्यवादः। बहु समीचीनतया उक्तम्। मोहिनी भगिनी। धन्यवादः। शुष्कपक्वबन्धैश्च ध्वांक्षेण क्षेपे कृत्यैरिणे संज्ञा कृत्यैरिणे संज्ञायां तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्व यश्च पात्रे समितादयश्च पूर्वकालैकसर्वजरत्पुराणानवकेवलाः समानाधिकरणेन
संज्ञायां तदितार्थोत्तरपदसमाहारे च संख्यापूर्वो द्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्यप्रयोगे विशेष्येण बहुलं जघन्यसमानमध्यमविराश्च श्रेण्यादयः कृतादिभिः तेन स्क्रीन न दृश्यामि अहं स्क्रीनं न दृश्यामि धन्यवादः तेन विशिष्टेनानन्य सन्महत्परमोत्तमोत्कृष्टाः पच्यमानैः वृन्दा कोडप्प विहान पाठयतु अस्तु पूज्यमानैः वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौ जातिपरिप्रश्ने किं क्षेपे धेनुवशावे ಸ್ವಲ್ಪ ಝೂಮ್ ಮಾಡೋ ಸ್ವಲ್ಪ किम विहान की प्लीज ज़ूम लिटिल बिट धन्यवाद पोटायुवतिस्तोककतिपयगृष्ठिधेनुवशावेहत्बष्कयाणि प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः प्रशंसावचनैश्च युवाखलति पलितवलिनजरतिभिः कृत्यतुल्याख्याम् अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्यां मयूरव्यं संकादयश्च मयूरव्यंसकादयश्च समर्थः अन्यपदार्थे च सिद्धशुष्कसन्महत् द्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः धन्यवादाः धन्यवादः ना गुदावल्ली अनम्यूट करो तो विहान आं सर कृष्णा महोदय
नमस्कारः महोदय। वेङ्कटरामन् महोदय, नमस्कारः वेङ्कटरामन्, महोदय। आमाम्। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमपादः समर्थपदविधिः मंत्रिते पराङ्गवत् स्वरे राक् समासः सह सुपा अव्ययी भावः अव्ययं विभक्ति समीप स्मृति वृद्ध्यार्थभावत्यया सम्प्रति शब्द प्रादुर्भाव पंचाद्य पश्चाद्यथा पश्चाद्यातानुपूर्व्य यौगपद्य सादृश्य संपत्ति सांकल्यान्त वचनेषु यथा सादृश्ये यावदवधारणे सुप्रतिना मात्रार्थे अक्षशालका संख्यापरिणा विभाषा अपपरिबहिरञ्चवः पंचम्या आंग मर्यादाभिविद्योः लक्षणेनाभिप्रति अभिमुख्ये आविमुख्ये अनुर्यत्समया यस्य सायामः तिष्ठदुप्रभृतीनि च तिष्ठदुप्रभृतीनि च Venkataraman Mahodaya, Tadgu, first you tell that. Tadgu. Okay. Dishtadgu प्रवृत्ति च Very good. Right. वारे मध्ये पष्टया वा संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायां तत्पुरुषः द्विकुश्च द्वितीयासितातित धन्यवादः महोदय. धन्यवादः. So Krishna Gudavalli. Bhagini va? I am Krishna's mother, Sharada. Oh, oh, extremely sorry. I am using my son's account. I don't know how to get in, so he gives it now, so I use it. I don't know to change. Just you have to click there and say rename. No, his computer, I don't want to do it also because again, I don't want to trouble him. He's giving his laptop enough. Sharada Bhagini, vadatu. Yeah, which one? Dvitiyadhyaye prathama pada. 20. 21. Nadi bischa अन्य पदार्थे च संज्ञायां तत्पुरुषः द्विगुश्च द्वितीया श्रीतातीतपति पतितगतात्यस्त प्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे सामी कालाः अत्यंत संयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृश समोनार्थकल मिश्रलक्षणैः कर्तृकरणे कृता बहुलं कृत्यैर्दिकार्थ वचने अन्नेन
व्यञ्जनं भक्ष्ये भक्ष्येण भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः पंचमी भजेन पंचमी भयेन अपेतापोड मुक्तपतिता स्थैर्यप्यः स्तोकान्ति कदूरार्थ कृच्छ्राणिक्तेन सप्तमी शौण्डैः सिद्ध धन्यवादः थैंक यू धन्यवादः यामिनी श्रीनिवासन नमो नमः सिद्धशुष्कपक्वबन्धैश्च द्वाङ्क्षेण क्षेपे कृत्यैर्वृणे संज्ञायां तेनाहोरात्राव्यवाः तत्र क्षेपे वयवाः तेनाहोरात्रवयवाः तत्र क्षेपे एकनिमिषं भगिनी तेनाहोरात्रावयवाः तेनाहोरात्रावयवाः वेरी गुड तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैके सर्वजरत्पुराण नवकेवला समानाधिकरणेन दिक्संख्ये संज्ञायां तद्धितार्थोत्तरपद समाहारे च संख्या पूर्वो द्विगुः कृत्सितानि कुत्सनैः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्या प्रयोगे विशेषणं विशेष्येन बहुलं पूर्वापरप्रथमचरम जघन्य समान मध्यम वीराश्च श्रेण्यादय कृतादिभिः तेन नैवशिष्टेनान्य सन्महत्परमोत्कृष्टाः पूज्यमानैः वृन्दाकरनागकुञ्जरैः वृन्दारकनागकुञ्जरैः पूज्यमानं धन्यवादः महोदय रविचंद्र सीतारामन इदानीं श्रूयते वा श्रूयते 300 वित् पूज्यमानम् ओके कतरकतमौ जाति परिप्रश्ने किं क्षेपे ओटा युवति स्तोक कतिपय गुष्टि धेनुवशावेहत् बष्कयणी प्रवक्तृ श्रोत्रियाध्यापक धूर्तैर्जातिः प्रशंसावचनैश्च युवा खलति पलित वलिन जरतीभिः कृत्यतुल्याख्या जात्या कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्या मयूर व्यंसकादयश्च समर्थ अन्यपदार्थे च सिद्धशुष्क सन्महद्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः धन्यवादाः महोदय we will go one more round and finish one
द्वितीयाध्याये प्रथमः पादः. Anybody? Can I continue? Anybody willing to? Sri Kumari. नमस्ते महोदय. अथ पाणिनीयसूत्रपाठे द्वितीय अध्याये प्रथमः पादः समर्थः पदविधिः. सुबामन्द्रिते पराङ्वत् स्वरे प्राक्कडारात् समासः सह सुपा अव्ययी भावः. अव्ययं विभक्ति समीप समृद्धिर्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चाद्यधानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्तवचनेषु यथा सादृश्ये यावदवधारणे सुप्रतीना मात्रार्थे अक्षशलाका संख्या परेणा विभाषा अपपरिबहिरञ्चव पंचम्या आङ्मर्यादाभिविध्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य छायामः तिष्ठदग्गु प्रभृतीनि च पारे मध्ये तिष्ठद्गु प्रभृतीनि च तिष्ठद्गु प्रभृतीनि च पारे मध्ये षष्ट्या वा संख्यावंश्येन नदीभिश्च अन्यपदार्थे. धन्यवादः. धन्यवादः. रंगराजन. You're able to hear me, sir? From 21, is it? अन्यपदार्थे च. अन्यपदार्थे च संज्ञायां तत्पुरुषः द्विगुश्च द्वितीयाश्रितातीतपतितगतात्यस्थप्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे सामी कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृश समोनार्थकलहनिपुणमिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पंचमी भयेन अपेताफोडमुक्तपतितापत्रस्तैरल्पशः स्तोकान्ति कदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः. धन्यवादः महोदय. रञ्जनी राधाकृष्णन्. नमस्ते महोदय, मीनाक्षी अस्मि अत्र. वदतु. सिद्धशुष्कपक्वबन्धैश्च ध्वांक्षेण क्षेपे कृत्यैर्ऋणे संज्ञायां क्तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैकसर्वचरत्पुराणनवकेवलाः समानाधिकरणेन दिक्सङ्ख्ये संज्ञायां तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वोद्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्यप्रयोगे विशेषणं विशेष्येण बहुलं पूर्वापरप्रथमचरमजघन्यसमानमध्यमध्यमवीराश्च श्रेण्यादयः कृतादिभिः तेन नं विशिष्टेनानै सन्महत्तमोत्तमोत्कृष्टाः पूज्यमानैः. तावदेव महोदय. पूर्णं वदतु. वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौ जाति परिप्रश्ने किं क्षेपे
पोटायुवतिस्तोककतिपयगृष्टिधेनुवशावेहद्पष्कयणी प्रवक्तृक्षो श्रोत्रियाध्यापकधूर्तैर्जातिः प्रशंसावचनैश्च युवा खलति पलितवलिनजरतीभिः कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च समर्थोऽन्यपदार्थे च सिद्धशुष्कसन्महद्वादश। धन्यवादाः महोदय। धन्यवादाः. So I think we have practiced the second adhyaya prathama pada quite a number of times today. Based on this, I think people who have not got a hold on that should have got a hold on this. So we will be continuing on second pada and we will practice first adhyaya, fourth pada also we have to practice like this once. After that, I think we can go to the third pada of second adhyaya. So don't miss the class. These classes are very useful because you hear to these people reciting. So based on that, you can by heart on your own. That means you listen, and you by heart. That is also another way of memorizing. Dhanyavadaha. Thank you very much. We will meet day after tomorrow, 5 o'clock. Loka samasta sukhino bhavantu. Sarvebhyah namaskaraha. Ram Ram Ram.